महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमानप्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमानप्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः
मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमानप्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता
पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः
भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः
कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमानप्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमानप्रमये पराक्रमः सिंहारूढो गजारूढो
हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः
सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणादिशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्तिदैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमानप्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणादिशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्तिदैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः
त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी
महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणादिशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणादिशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः
अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कसृष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः
महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः
कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीशश्च तुष्कशिष्टिकालामयः ऋग्यजुस्सामतर्त्वात्मा मल्लकासुरभञ्जनः त्रिमूर्ति दैत्यमदनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महाज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकभयङ्करः रोगहन्ता प्राणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतत्त्वज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः महाशास्ता महादेवो महादेवसुतो व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो श्रीमान् प्रमये पराक्रमः सिंहारूढो गजारूढो हयारूढो महेश्वरः नानाशस्त्रधरो नर्घो
नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महानीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवभद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः